मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। अग्रिमसूत्रं वर्तते ऋत्यकः इति। ऋत्यकः इति सूत्रम्। ऋत्यकः इति ऋति अकः इति द्विपदात्मकं सूत्रं वर्तते। तत्र भवान् म्यूट् करोतु अत्र सौण्ड् भवति, कोलाहलः भवति। भवतु। इदानीं ऋत्यकः इत्यस्ति। ऋति अकः इति द्विपदात्मकं सूत्रम्। अत्र इकोसवर्णे शाकल्यस्य ह्रस्वश्च इति सूत्रम् अनुवर्तते। इकोसवर्णे शाकल्यस्य, परन्तु असवर्णः इति अत्र निवृत्तं भवति। असवर्णः इत्यस्य न इकः असवर्णे इति अत्र नानुवर्तते। कुतः इत्युक्ते अकः इति सूत्रे एव विद्यते। अतः पूर्वसूत्रात् इकः असवर्णे इति नानुवर्तते। एवं येङपदान्तादति इति सूत्रेण पदान्तात् इति अनुवर्तते। तच्च षष्ट्यन्ततया विपरिणम्यते। ततः पदान्तस्य अकः ऋति ह्रस्वः वा स्यात्। ह्रस्वः प्रकृत्या भवति ह्रस्वश्च इति च इति अनुवर्तते। चकारात् तत्र प्रकृत्यान्तपादम् इति सूत्रेण प्रकृतिभावः इत्यप्यनुवर्तते। तथा च एवं सूत्रार्थः सम्पद्यते। पदान्तस्य अकः ऋतिपरे प्रकृतिभावः ह्रस्वश्च इति, ह्रस्वः अपि भवति इति। तथा च अत्र उदाहरणं भवति ब्रह्मा ऋषिः इत्यस्ति। ब्रह्मा ऋषिः इत्यत्र पदान्त अग्वर्णः नाम, पदान्तः अक्वर्णः नाम अत्र भवति ब्रह्मा इत्यत्र विद्यमान आकारः। तस्य परे किं वर्तते इत्युक्ते ऋषिः इति ऋकारः विद्यते। तथा च ऋकारे सति ऋतिपरे इत्युक्तवन्तः। ऋतिपरे ह्रस्वः एवं प्रकृतिभावश्च भवति इति। तथा च ब्रह्मा इत्यत्र विद्यमान आकारस्य ह्रस्वः भवति एवं प्रकृतिभावश्च भवति इति कृत्वा अत्र ब्रह्म ऋषिः इति रूपं भवति। परन्तु सोऽपि शाकल्यमते इति, शाकल्य इत्यपि अनुवर्तते तत्र। तथा च शाकल्याचार्याणां मते एव भवति, न तु महर्षिपाणिनिमते। अतः विकल्पः इत्यपि ज्ञायते। तथा च यदा तावत् ह्रस्वसमुच्चितः प्रकृतिभावः न भवति, ह्रस्वसमुच्चितप्रकृतिभावः न भवति, तदा तावत् किं भवति, आद्गुणः इति सूत्रेण गुणः भवति। स च गुणः रपरत्वेन, उरण्रपरः इति सूत्रेण रपरत्वेन आगत्य किं ब्रह्मर्षिः इति रूपं सिद्ध्यति इत्यभिप्रायः। अत्र प्रश्नः क्रियते, भोः पदान्ताः इति कुतः? पदान्तात् अकः इत्युक्तवन्तः। अर्थात् पदान्तस्य अकः, पदान्तस्य इति कुतः इति चेत्, यदि पदान्तस्य अकः इति न वदामः तर्हि आर्च्छत् इत्यत्र समस्या भवति। आर्च्छत् इति यद्यपि तत्र ऋच्छत् इति धातुः वर्तते, ऋच्छत् इति धातुः, ऋगतौ इति धातुः, ऋगतौ धातोः लङ्लकारे किं भवति, पाग्राद्मास्ताम्नाडान् दृश्यर्ति सर्ति पिबजिग्रमनतिष्ठदमयच्च पश्यर्च सीदा दौशीयसीदाः इति सूत्रेण किं भवति, तत्र ऋच्छ इति आदेशः भवति। ऋच्छ इति आदेशः। तथा च ऋगतौ धातोः ऋच्छ, ऋच्छति, तत्र इतश्च इति इकारः गच्छति चेत् ऋच्छत् इति भवति। ऋच्छत् इत्यवस्थायां तत्र आडजादीनाम् इति सूत्रेण आडागमः भवति।
आडागमे सति आटश्च इति वृद्धिः भवति। वृद्धौ तत्र किं भवति आर्च्छत् इति रूपं सिद्ध्यति यद्यपि, परन्तु इदानीम् आडजादीनाम् इति आडागमे सति तदा वृद्धिः न स्यात्। किन्तु अनेन सूत्रेण यदि ऋत्यकः इति सूत्रे पदान्तस्य इति न वदामः तर्हि सूत्रार्थः एवं सम्पन्नः भवति, अकः ऋतिपरे प्रकृतिभावः ह्रस्वश्च इति। तथा च अकः इत्युक्ते अत्र आऋच्छत् इत्यत्र आकारः अग्वर्णः वर्तते, एवं परे तावत् ऋकारः विद्यते। तथा च तत्रापि किं स्यात् ह्रस्वसमुच्चितप्रकृतिभावः स्यात्। तथा च अऋच्छत् इति एकं रूपं सञ्जायेत, परन्तु तच्च रूपम् अनिष्टं रूपम् अस्माकम्। अतः तन्निवृत्त्यर्थम् अत्र पदान्ताः इत्युक्तवन्तः। पदान्तस्य इदानीं पदान्तस्य अकः ह्रस्वः भवति, ह्रस्वसमुचितप्रकृतिभावः, परन्तु आ इत्यस्य पदसंज्ञा नास्ति। कुतः? सुप्तिङन्तं पदम् इत्युक्तत्वात् सुबन्तं तिङन्तं च पद, अर्थात् आर्च्छत् इत्यस्य पदसंज्ञा वर्तते, पदसंज्ञं भवति, परन्तु आरुच्छत् इत्यत्र विद्यमान आकारस्य पदसंज्ञं नास्त्येव। अतः तस्य पदसंज्ञस्य अभावात् तत्र ह्रस्वसमुच्चितप्रकृतिभावः न भवति इत्यभिप्रायः। अतः आर्च्छत् इत्येव वृद्धिः आगत्य आर्च्छत् इति रूपं सिद्ध्यति। एवं समासेऽप्ययं प्रकृतिभावः इति, समासे अपि अयं प्रकृतिभावः इति वक्ति, समासेऽपि भवति इति। एवञ्च सप्त ऋषीणाम् इत्यस्ति, सप्त च ते ऋषयश्च सप्तर्षयः तेषां सप्तऋषीणाम् इति भवति यद्यपि, परन्तु सप्त ऋषीणाम् इत्यवस्थायां किं भवति, तत्र सप्त इत्यत्र यद्यपि सप्त इत्यत्र दीर्घः नास्ति भवतु नाम, अथापि किं भवति अत्र प्रकृतिभावः भवत्येव। समासेऽपि अयं प्रकृतिभावः इत्युक्तत्वात्। तथा च सप्त इत्यत्र प्रकृतिभावः भवति, यद्यपि ह्रस्वः न भवति, ह्रस्व एव विद्यते तत्र, तथापि ह्रस्वस्य ह्रस्वः एव भवति इत्यभिप्रायः। तथा च ह्रस्वसमुच्चितप्रकृतिभावः अत्रापि आगत्य किं भवति, सप्त ऋषीणाम् इति रूपं सिद्ध्यति। स च विकल्पः इत्युक्तत्वात् प्रकृतिभावः, यदा प्रकृतिभावः न भवति तदा गुणः आगत्य सप्तऋषीणाम् इति रूपं सिद्ध्यति इत्यभिप्रायः। एवम् अनन्तरं पूर्वं तावत् प्लुतप्रगृह्य अचिनित्यम् इति सूत्रे, तत्र सूत्रे प्लुतप्रगृह्याः इति सूत्राकाङ्क्षितप्लुतप्रगृह्ययोः मध्ये प्रथमोपात्तप्लुत, प्लुतः इत्युक्तवन्तः, प्रथमोपात्तः प्लुतः, स च तच्च प्लुतप्रकरणम् इदानीम् आरभ्यते। तत्र वाक्यस्य टेः प्लुत उदात्तः, वाक्यस्य टेः प्लुत उदात्तः इति सूत्रम्। इदञ्च सूत्रं किं सूत्रम् इत्युक्ते अधिकारसूत्रम् इति कथ्यते। अधिकारसूत्रम् अर्थात् अधिकारः नाम पूर्वमेव उक्तवान्, उत्तरत्र अधिक्रियते अनुवर्तते इति। एवं तस्य लक्षणं वक्तव्यं चेत् स्वदेशे अर्थशून्यत्वे सति उत्तरोत्तरसम्बन्धित्वम् इति। अर्थात् स्वदेशे, अर्थात् स्वदेशे नाम तस्मिन्नेव सूत्रे वाक्यस्य टेः प्लुत उदात्तः इत्यस्ति सूत्रं, परन्तु तत्र अर्थशून्यत्वं, वाक्यार्थः नास्ति तत्र, परन्तु उत्तरसूत्रे आगत्य तत्सूत्रं किं करोति, वाक्यार्थं जनयति। तत्सूत्रं स्वदेशे अर्थशून्यत्वे सति उत्तरोत्तरसम्बन्धित्वम् इति। तथा च अत्र
वाक्यस्य टेः एवं पदस्य इत्यपि सूत्रम् अनुवर्तते अत्र अधिकारसूत्रं वर्तते तथा च वाक्यस्य टेः पदावयवस्य प्लुतः भवति स च उदात्तः अपि भवति इत्युक्तवन्तः तथा च किं भवति इदानीं श्रूयते वा भोः न श्रूयते श्रूयते वा मानसमहोदय हरे कृष्ण आचार्य नमस्कार आचार्य हाँ कट्ट भवतु लाइट आचार्य एवं एवं करोमि वा अस्मिन्नेव मोबैल् मध्ये एव करोमि जी भवतु कति पर्यन्तं श्रुतम् इदानीं जी अस्मिन्नेव कुर्मः इदानीं श्रुतं वा ऋत्यकः इति सूत्रस्य सम्पूर्णं व्याख्यानं श्रुतं खलु तत्र सप्तऋषीणां तत्र भवति हा एवं वाक्यस्य टेः प्लुत उदात्तः इति एवं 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 वाक्यस्य टेः प्लुत उदात्तः इति इदानीं पूर्वं तावत् प्लुतप्रगृह्य अचिनित्यम् इति सूत्रे प्लुतप्रगृह्य इति पदद्वयं वर्तते तत्र विद्यमान प्रथम उपात्तपदं प्लुत इति पदं वर्तते तस्य व्याख्यानम् अर्थात् तस्य प्रकरणस्य आरम्भः क्रियते इदानीं तथा च वाक्यस्य टेः प्लुत उदात्तः इति वाक्यस्य टेः प्लुत उदात्तः इदं सूत्रम् अधिकारसूत्रम् इति कथ्यते अधिकारसूत्रं नाम स्वदेशे अर्थशून्यत्वे सति उत्तरोत्तरसम्बन्धित्वम् इति यद्यपि उत्तरत्र अनुवर्तते अधिकारं नाम अधिक्रियते अनुवर्तते इत्यधिकारः इति तस्य लक्षणम् एवं भवति स्वदेशे अर्थशून्यत्वे सति उत्तरोत्तरसम्बन्धित्वम् इति अर्थात् स्वदेशे अर्थात् तस्मिन्नेव सूत्रे अर्थस्य शून्यत्वं तत्र वाक्यार्थः न भवति वाक्यस्य अर्थः कः इति न ज्ञायते परन्तु उत्तरसूत्रे तावत् तस्य वाक्यार्थस्य ज्ञानं जनयति इत्यभिप्रायः तथा च वाक्यस्य टेः प्लुत उदात्तः इत्यस्ति अत्र पदस्य इत्यपि अनुवृत्तं वर्तते तथा च एवम् इदानीं सूत्रार्थः सम्पद्यते वाक्यस्य टेः पदावयवस्य प्लुतः भवति स च उदात्तः इति उदात्तः अपि भवति इति अभिप्रायः भवति तथा च इदानीम् उत्तरसूत्रं प्रत्यभिवादे अशूद्रे इति प्रत्यभिवादे अशूद्रे प्रत्यभिवादकाले अशूद्रे अर्थात् शूद्रभिन्नविषये वाक्यस्य टेः प्लुतः भवति उदात्तः इति अत्र अयं सूत्राभिप्रायः अशूद्रे इत्युक्तत्वात् प्रत्यभिवादे अशूद्रे इत्युक्तत्वात् वाक्यस्य टेः प्लुतः उदात्तः इत्यधिकारसूत्रं वर्तते अशूद्र इति न शूद्रः अशूद्रः इत्यभिप्रायः तस्य विग्रहवाक्यं भवति तथा च तद्विषयः प्रत्यभिवादः अर्थात् द्विजातिविषयः इत्यर्थः द्विजातिविषयः नाम यः द्वेधा जायते सः द्विजः द्वेधा जायते कथमित्युक्ते ब्राह्मणस्य एवं क्षत्रियस्य एवं वैश्यस्यापि उपनयनसंस्कारः विद्यते उपनयनसंस्कारः तथा च पूर्वं तावत् तस्य जननं मातुः गर्भे भवति तस्य एकजन्म अनन्तरम् उपनयनकाले पुनरेकवारं सः जायते तथा च तत्र द्वेधा तस्य जन्म भवति अतः द्विजातिः
परन्तु शूद्रस्य तावत् एतादृशसंस्कारः नास्ति, अर्थात् उपनयनसंस्कारः नास्ति तस्य। अतः अत्र अशूद्रः नाम द्विजातिविषयः इत्यर्थः। द्विजातिविषयः प्रत्यभिवादः, अर्थात् विधिवत् अभिवादयमानं प्रति विधिवत् आशीर्वचनं। प्रत्यभिवादं नाम इदानीं यः कोऽपि अस्माकं नमस्कारं करोति चेत् तस्य प्रतिनमस्कारं क्रियते खलु, सः न अत्र विवक्षितः, सः नमस्कारः तादृशनमस्कारः न विवक्षितः, अपि तु यदि कनिष्ठः आगत्य नमस्कारं करोति चेत् तस्य आशीर्वचनवाक्यं यद्भवति तत् प्रत्यभिवादशब्देन अत्र स्वीकृतः वर्तते, तादृशवाक्यं स्वीकृतं वर्तते इत्यभिप्रायः। तथा च अत्र सूत्रार्थः एवं भवति, इदानीम् अशूद्रविषये अर्थात् द्विजातिविषये अशूद्रविषये प्रत्यभिवादे यद्वाक्यं तस्य टेः प्लुतः स्यात् स च उदात्तः इति। स च उदात्तः। इदानीम् अत्र तस्य दृष्टान्तः दीयते। इदानीं कः दृष्टान्तः इत्युक्ते अभिवादये देवदत्तोऽहम् इति प्रथमतः देवदत्तः आगत्य आचार्यं नमस्कारं करोति। सः तत्र अभिवादये देवदत्तोऽहम् अभिवादनं करोमि। अभिवादनं नाम वामहस्तेन वामश्रोत्रं दक्षिणहस्तेन दक्षिणश्रोत्रं च संस्पृश्य गोत्रप्रवरं वदति खलु, गोत्रप्रवरं, तादृशगोत्रप्रवरस्य अभिवादनं, गोत्रप्रवरम् उक्त्वा नमस्कारं करोति चेत् तस्य अभिवादनम् इति अभिवादनप्रक्रिया इति कथ्यते तादृशस्य। तथा च अभिवादये देवदत्तोऽहम् इति अहं नमस्करोमि, अहं देवदत्तः नमस्करोमि इत्युक्तवान् कश्चन व्यक्तिः, कनिष्ठः। तदा गुरुः वदति आयुष्मान् भव देवदत्ता इति। अत्र आयुष्मान् भव इति प्रत्यभिवादवाक्यम्, इदं प्रत्यभिवाद। तच्च प्रत्यभिवादवाक्यं कस्मिन् विषये? अशूद्रविषये। देवदत्तः कश्चन ब्राह्मणः वर्तते, तथा च तस्मिन् विषये एतादृशवाक्यस्य प्रयोगे तत्र किं भवति? आयुष्मान् भव देवदत्ता। वाक्ये विद्यमान टी नाम तत्र विद्यते, टी नाम अन्तिमवर्णः। देवदत्ता इत्यत्र विद्यमान तकारोत्तर अकारः, तथा च तादृश तकारोत्तर अकारस्य किं भवति? प्लुतः भवति अनेन सूत्रेण। तथा च प्लुते सति तत्र किं भवति? आयुष्मान् भव देवदत्ता इति भवति। एवम् अवगतं वा? एवम् अनन्तरं तत्र वार्तिकं वक्ति स्त्रियां न इति। स्त्रियां न इत्युक्ते एतादृश प्रत्यभिवादनवाक्ये प्लुतः भवति, परन्तु कदा न भवति इत्युक्ते स्त्रीलिङ्गे, अर्थात् स्त्रीविषये। यदि प्रत्यभिवादवाक्यं स्त्रीविषये भवति चेत् तदा एतादृश प्लुतः न भवति इत्यभिप्रायः। उदाहरणार्थम् इदानीं काचन गार्गी इति आगच्छति, गार्गी आगत्य अभिवादये गार्गी अहं गार्ग्यहम् इति वक्ति सा, तदा आयुष्मती भव गार्गी इति। गार्गी इति तत्र सम्बोधनवाक्यं, तथा च आयुष्मती भव गार्गी इत्येव भवति। तत्र गार्गी इति प्लुतः न भवति इत्यभिप्रायः। अवगतं वा? एवम् अनन्तरं वक्ति नाम गोत्रं वा यत्र प्रत्यभिवादनवाक्यान्ते प्रयुज्यते तत्रैव प्लुतः इष्यते इति। अयञ्च प्लुतः कस्य भवति इत्युक्ते नाम्नः अथवा गोत्रस्य, नाम्नः अथवा गोत्रस्य भवति, न तु अन्यस्य भवति इत्यर्थः। अर्थात् इदानीं तत्र किं देवदत्त इति नाम विद्यते,
अतः नाम विद्यते इति कृत्वा तस्मादुपरि प्लुतः भवति, देवदत्ता इति भवति। परन्तु यत्र नाम वा गोत्रं वा न भवति चेत् तत्र प्लुतः अपि न भवति। उदाहरणार्थम् इदानीं कश्चन अभिवादये अहम् इति वक्ति, तस्य प्रत्यभिवादनं करोति आयुष्मान् येधि इति, आयुष्मान् भवान् येधि गच्छ इति वक्ति, तत्र नाम न विद्यते, आयुष्मान् इत्यस्ति, एवं येधि इति क्रियापदं वर्तते, परन्तु तत्र नाम नास्ति, गोत्रं वा नास्ति, अतः तत्र एतादृशप्लुतः न भवति इत्यभिप्रायः। एवम् अवगतं वा? जी। एवम् अनन्तरं भो राजन्यविषां वेति वाच्यं, भो राजन्यविषां वेति वाच्यं, राजन्य विषां, राजन्य नाम राज्ञः अर्थात राजानः, राजानः के भवन्ति? क्षत्रियाः, अर्थात क्षत्रिय विषये। एवं विषाम् इत्युक्ते वैश्यानां विषये इत्यभिप्रायः। भो इति प्रयोगे तस्य प्लुतः विकल्पेन भवति इत्यभिप्रायः, तस्य विकल्पेन भवति। इदानीं कश्चन आगत्य, क्षत्रियः आगत्य किं करोति? अभिवादये इति वक्ति सः, अभिवादये इति यदि वदति तदा आयुष्मान् येधि भोः इति, भोः इति इत्यत्र प्लुतः भवति इत्यभिप्रायः। आयुष्मान् येधि इन्द्रवर्मान्, यदा वर्मा इति शब्दः भवति चेत् वर्मन् इति, यद्यपि ब्राह्मणानां कृते शर्मन् इति प्रयोगः भवति, शर्मा इति। इदानीं भवतां विद्यापीठे रामशर्मा विद्यते खलु? सः ब्राह्मणः इत्यर्थः। शर्मा इति यदि भवति ब्राह्मणः, इदानीं वयं तथैव खलु अभिवादन अर्थात गोत्रप्रवरणो उच्चारणकाले तावत् मानसशर्मा अहम्बो अभिवादये, आर्यन् शर्मा अहम्बो अभिवादये इत्येव कथयामः। तत्र शर्मा इति यदि प्रयोगं कुर्मः ब्राह्मणविषयकः इति ज्ञायते। यदि वर्मा इति प्रयोगं कुर्मः चेत् तदा किं भवति? अयं क्षत्रियविषयकः इत्यभिप्रायः, वर्मा इति। एवं पालितशब्दस्य प्रयोगं कुर्मः चेत् वैश्यविषयकः भवति इत्यभिप्रायः। तथा च किं भवति? अत्र आयुष्मान् येधि इन्द्रवर्मन् इति, इन्द्रवर्मन्, आयुष्मान् येधि इन्द्रवर्मान् इति, वर्मा इति कः? क्षत्रियविषयकः। तथा च भो शब्दस्य प्रयोगे भो शब्दस्यापि भवति। तत्र राजन्य अर्थात क्षत्रियाणां बोधकपदप्रयोगे तस्यापि भवति, तत्र वर्मा इति प्लुतः भवति। एवं आयुष्मान् येधि इन्द्रपालिता इति, इन्द्रपालिता इति पालितशब्दादपि प्लुतः भवति इत्यभिप्रायः। अवगतं वा? आचार्य, इदं सर्वं व्यवहारेण एव भवति चर्य, मतलब अर्थात् पूर्वमेव एतादृश व्यवहारः आसीत्, अनन्तरं आम् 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 सत्यं। तथा च आचार्य पूर्वमेव एतादृशव्यवहारः आसीत्, तथा च यदि वयम् एतादृशव्यवहारं न कुर्मः तदा दोषः एव भवति। आम् सत्यं सत्यम्, एतादृशव्यवहारः कर्तव्यः अस्माभिः। यदि सम्यक् शब्दस्वरूपं सम्यक् ज्ञात्वा वयं शब्दस्य प्रयोगं कुर्मः चेत् महान् पुण्यप्राप्तिः, महती पुण्यप्राप्तिः वर्तते। कथं भाष्यकारः एवमेव वक्ति, एकः शब्दः सम्यक् ज्ञातः सुष्ठु प्रयुक्तः स्वर्गे लोके कामदुग्भवति इति वक्ति। अर्थात एकः शब्दः, एकस्य शब्दस्य सम्यक् ज्ञानेन सुष्ठु प्रयोगं कुर्मः चेत् स्वर्गे लोके अर्थात स्वर्गलोके अस्माकं कामदुक् अर्थात वयं किं कामयामः तत्सर्वमपि तत्र मिलति इत्यभिप्रायः। एवं भवतु। एतावदलमिति मन्ये। अग्रे पाठं करोमि चेत् अधिकं भवति।
अद्य अलं रात्रौ चिन्तनं वदन्तु अनन्तरं श्वः पाठं कुर्मः भवतु व्यासाय भवनाशाय शेषाय गुणराशाय युगाय शब्दविद्यामध्वाचनो नमः चक्रवर्ती